चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भोः नवभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंशत् वसुदलकलाश्रुत्रिवलया त्रिरेखाभिः सार्धम् तव शरणकोनाः परिणताः. 11th శ్లోకం అండి. चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भोः नवभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंशत् वसुदलकलाश्रुत्रिवलया त्रिरेखाभिः सार्धम् तव शरणकोणाः परिणताः. चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भोः नवभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंशत् वसुदलकलाश्रुत्रिवलया त्रिरेखाभिः सार्धम् तव शरणकोणाः परिणताः. चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भोः नवभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंशत् वसुदलकलाश्रुत्रिवलया त्रिरेखाभिः सार्धम् तव शरणकोणाः परिणताः. 11th శ్లోకం చదువుతున్నానండి. चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भोः नवभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंशत् वसुदलकलाश्रुत्रिवलया त्रिरेखाभिः सार्धम् तव शरणकोणाः ఏదో మాట్లాడుతున్నారు. మ్యూట్ లో ఉండరా అండి అందరూ? శిరీష గారు మ్యూట్ లో ఉన్నారా? మ్యూట్ లో ఉన్నాను మేడం. ఓ ఎవరన్నా చదువుతారండి? మేడం నేను చదువుతాను. ఓకే, లలిత గారు చదవండి. చతుర్భి శ్రీకంఠై శివయువతిభిః పంచభిరపి ప్రభిన్నాభిః శంభో నవభిరపి మూల ప్రకృతిభిః చతుశ్చత్వారింశత్ వసుధకలకలాశ్రుత్రివలయా त्रिरेखाभिः सार्धम् तव चरणकोणाः परिणताः. మీకు ఇక్కడ లాస్ట్ లైన్ లో చరణ అని ఉందా అండి, శరణ అని ఉందా? తవ శరణ ఉందా, తవ చరణ ఉందా మీ బుక్ లో లలిత గారు?